இன்று சங்கடகர சதுர்த்தியில் நினைத்த வேலையை மங்களமாக நிறைவேற்றும் ஸ்ரீ மகாகணபதி மங்களமாளிகா ஸ்தோத்திரம் பாராயணம் ஸ்ரீகண்ட பிரேமபுத்திராய கௌரி வாமாங்க வாசினே துவாத்ரிம் ஸ்ரீ ஸ்ரீகணேசாய மங்களம் आदिभुज्याय देवाय दन्तमोदकधारिणे प्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वपहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पासाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने श्रीविकटाकुवाहाय श्रीगणेशाय मङ्गलम् कृष्णश्रृङ्गाय जिताय क्षिप्राभीष्टार्तदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुभुज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्री श्रीगणेशाय मङ्गलम् सिन्धूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तघननाथाय विष्णवे धूमकेतवे द्रक्षाय पालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे दिवि देहाय जयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदराय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनी श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यत्पठित् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् इति श्रीकृष्णराजेन्द्रकृतश्रीमहागणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्